अभिवादये अहमस्मि गवीषद् द्विवेदी यत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखवार्ताः। फिजी प्रवासावधौ राष्ट्रपतिपदासीना द्रौपदी मुर्मू वर्या फिजी संसदि समबोधयत् विभिन्नक्षेत्रेषु देशयोः मिथः वर्धमानः सहयोगः अनया प्रशस्तः, देशयोः ऐतिहासिकसम्बन्धाः च स्मृताः। फिजी देशस्य च सर्वोच्च सम्मान पुरस्कृतेः अनन्तरं प्रसन्नता अभिव्यक्ता। लोकसभायां वित्तविधेयके अद्य भवेत् चर्चा। विनियोगविधेयकः ह्यः पारितं गतः आसीत्। तत्रैव राज्यसभायां विभिन्नमन्त्रालयानां कार्याचरणे अपि चर्चा प्रस्ताविता। नवदिल्ल्यां प्रथमस्य बिम्स्टेक व्यापारशिखरसम्मेलनस्य अद्य भवेत् आरम्भः। विदेशमन्त्री डॉ एस जयशङ्करः सम्मेलनम् उद्घाटयेत्। वाणिज्योद्योगमन्त्री पीयूषगोयलः अपि भवेत् सम्मिलितः। अद्य प्रभृति द्विदिवसीय प्रवासे अयोध्यायां भवेत् मुख्यमंत्री योगी आदित्यनाथः। विकासकार्याणां कुर्यात् समीक्षणम्। बांग्लादेशे अंतरिम प्रशासन निर्मितिपरं कार्याचरणं। विद्यमानसंसदः स्थगनानन्तरं राष्ट्रपतिः मोहम्मद शहाबुद्दीन इत्यसौ उक्तवान् यत् देशे अंतरिम प्रशासनस्य भवेत् संघटनं। तत्रैव विद्यमानस्थितौ भारतस्य अस्ति दृष्टिः। संयुक्तराष्ट्रेण कृतं शान्तिपरम् आह्वानम्। पेरिस ओलिम्पिक इति प्रतियोगितायाम् अद्य अन्त्यचक्रप्रवेशाकाङ्क्षया क्रीडाङ्गणे अवतरेत् भारतीयं हॉकीदलम्। उपान्त्यचक्रे जर्मनीदेशेन सह भवेत् क्रीडासाम्मुख्यम्। तत्रैव टोक्यो ओलिम्पिक इत्यस्य स्वर्णपदकविजेता नीरज चोपड़ाः अद्य भवेत् क्रीडाङ्गणे। प्रवेशार्हतायां कुर्यात् सहभागम्। राष्ट्रपतिपदासीनायाः द्रौपदी मुर्मू वर्यायाः देशत्रयाणां यात्रायाः प्रथमचरणे सा फिजी देशं प्राप्तवती। फिजी देशस्य उपप्रधानमन्त्रिणा विमानप्रसादेन राष्ट्रपतिवर्यायाः द्रौपदी मुर्मू इत्यस्याः औपचारिकं स्वागतं कृतम्। राष्ट्रपतिपदासीनायै द्रौपदी मुर्मू वर्यायै फिजी गणराज्यस्य सैन्यबलेन गार्ड ऑफ ऑनर इति विशेषसम्माननं प्रदत्तं गतम्। तत्रत्य फिजी देशस्य बालाः अपि राष्ट्रपतिवर्यायाः आगमनेन उत्साहिताः दृष्टाः। ते च हस्तेषु त्रिवर्णध्वजैः सह राष्ट्रपतिवर्यायाः स्वागतं कृतवन्तः। फिजी देशस्य प्रधानमन्त्रिणः उपस्थितौ राष्ट्रपतिवर्यायाः फिजी देशस्य पारम्परिकशैल्यां स्वागतम् अभवत्। राष्ट्रपतिवर्या स्वागतसमारोहाय सर्वेभ्यः धन्यवादज्ञापनं कृतवती। सहैव स्वीयपरम्पराः रिक्थञ्च संरक्षणाय फिजी वासिनां प्रशंसनं कृतवती। राष्ट्रपतिवर्यया उक्तं यत् एताः परम्पराः सर्वासां संस्कृतीनाम् अभिज्ञानेन सह शक्तीकरणस्य अपि महत्त्वपूर्णाङ्गत्वेन सन्ति। It is my great honor to meet you all, the elected representatives of Fiji, in this temple of democracy. I bring to you the greetings of 1.4 billion of your brothers and sisters in the largest democracy of the world, India. I thank the Honorable Speaker for giving me this opportunity. This is a reflection of the close relations between our two countries. I am deeply honored by conferment of the compassion of the Order of Fiji this morning by President of India. This honor is a reflection of the deep ties of friendship between our two countries.
बांग्लादेशे राजनीतिकसङ्कटं प्रवर्तमानमस्ति। शेख हसीना इत्येषा प्रधानमन्त्रिपदात् त्यागपत्रं लिखितवती। सा गतापराह्णे सार्धद्विवादने एकेन सैन्योदग्रयानेन बङ्गाभवनतः अनुजया शेख रेहाना इत्यनया सह सुरक्षितस्थानं प्रति प्रस्थिता आसीत्। एतस्मिन् अवधौ च प्रदर्शनकारिणः अपराह्णे प्रायः 3 गोनो भवनस्य द्वारम् उद्घाटितवन्तः। प्रधानमन्त्रिणः आवासपरिसरे च प्रविष्टवन्तः। विपक्षं विरुध्य प्रवर्तमाने एतस्मिन् प्रदर्शने एतावता शताधिकाः जनाः मृताः सन्ति, येषु 13 आरक्षिणः, 6 संख्याकाः च पत्रकाराः सम्मिलिताः सन्ति। तत्र नाम जुलै मासारभ्य एव हिंसाप्रकरणानि समक्षम् आयान्ति। बांग्लादेशे च हिंसामालक्ष्य तत्र ऑगस्ट मासस्य 5 दिनाङ्कात् अर्थात् ह्यः आरभ्य दिनत्रयं यावत् अवकाशः घोषितः आसीत्। अथ जनसञ्चरणरोधः अपि सूचितः आसीत्। सैन्यबलानि तत्र मार्गेषु निरीक्षणं कुर्वन्ति। ध्यातव्यं यत् प्रदर्शनकारिणः शेख हसीना इत्यस्याः नेतृत्वे प्रवर्तमानेन प्रशासनेन असन्तुष्टाः आसन्। प्रतिवेशिदेशे हिंसायाः अनन्तरं सञ्जाते राजनीतिकसङ्कटविषये भारतेन पूर्णतया निरीक्षणं क्रियते। बांग्लादेशे एतासां घटनानाम् अनन्तरं प्रवर्तितपरिस्थितेः समीक्षायै प्रधानमन्त्रिणः नरेन्द्रमोदिनः अध्यक्षतायां सुरक्षाप्रकरणेषु मन्त्रिमण्डलसमितेः उपवेशनम् अभवत्। उपवेशने प्रधानमन्त्रिणे नरेन्द्रमोदिने बांग्लादेशस्य परिस्थितिविषये सम्बद्धजनैः सूचना प्रदत्तं गता। उपवेशने रक्षामंत्री राजनाथ सिंह, गृहमंत्री अमित शाह, विदेशमंत्री डॉ एस जयशंकर, वित्तमंत्रिपदासीना निर्मला सीतारामन वर्या च उपस्थिताः आसन्। बांग्लादेशे अधुना राजनीतिकं संकटं प्रवर्तमानमस्ति इति विदितमेव। एतस्याम् अस्थिरतायां बांग्लादेशे राष्ट्रपतिः मोहम्मद शहाबुद्दीन इत्यसौ ढाकायाः बङ्गभवने एकस्य उपवेशनस्य आध्यक्ष्यं विहितवान्। एतस्मिन् उपवेशने त्रयाणां सशस्त्रबलानां प्रमुखाः, विभिन्नराजनीतिकदलानां नेतारः च भागं गृहीतवन्तः। उपवेशने आरक्षणविरोध्यान्दोलने मृतानां जनानां स्मृतौ एकः शोकप्रस्तावः प्रस्तुतः। सहैव दिवङ्गतानाम् आत्मशान्त्यर्थं प्रार्थना अपि तत्र कृता। संयुक्तराष्ट्रस्य महासचिवः एंटोनियो गुटेरेस इत्येषः कथितवान् यत् प्रधानमन्त्रिपदासीनायाः शेख हसीना इत्येतस्याः पदत्यागानन्तरं सैन्याधिकारिभिः, राजनीतिकाधिकारिभिः च सम्मिल्य कार्यं करणीयं, येन बांग्लादेशे शान्तिपूर्णं लोकतान्त्रिकपरिवर्तनं भवेत्। गुटेरेस इत्येतस्य उपप्रवक्ता फरहान हक इत्येषः उक्तवान् यत् संयुक्तराष्ट्रस्य महासचिवः एंटोनियो गुटेरेस इत्येषः साम्प्रतिके समये बांग्लादेशस्य जनैः समम् ऐक्यभावनया तिष्ठति, अथ तेषां लोकतान्त्रिकमानवाधिकाराणां पूर्णसम्माननं समाह्वानं करोति। संयुक्तराज्यामेरिकादेशेन कथितं यत् बांग्लादेशे अन्तरिमप्रशासनस्य स्थापनाविषये समेऽपि निर्णयाः लोकतान्त्रिकसिद्धान्तानुगुणं कर्तव्याः। अत्रान्तरे संयुक्तराज्यामेरिकादेशेन एतदपि प्रतिपादितं यत् सः हिंसायाः समाप्तेः उत्तरदायित्वस्य आवश्यकतायाः च समर्थनं करोति। गतदिने वाशिंग्टन नगरे वार्ताहरान् सम्बोधयन् संयुक्तराज्यामेरिकादेशस्य विदेशविभागीयः प्रवक्ता मैथ्यू मिलर इत्येषः उक्तवान् यत् सः हिंसायाः समापनार्थम् उत्तरदायित्वम् अवलम्ब्य च ध्यानं केन्द्रितं करोति इति। विदेशमंत्री डॉ एस जयशंकरः नवदिल्ल्यां प्रथम बिम्स्टेक व्यापार शिखर सम्मेलनम् उद्घाटयेत्। केन्द्रीय वाणिज्योद्योग मंत्री पीयूष गोयलः अन्यनेतारः च एतस्मिन् सम्मेलने भागग्रहणं कुर्युः। व्यापार शिखर सम्मेलनस्य प्रथम संस्करणस्य उद्देश्यं बहुक्षेत्रीय प्राविधिकार्थिकसहयोगाय बिम्स्टेक समूहस्य सदस्यदेशेषु व्यापारनिवेशसम्बन्धमाध्यमेन अधिकं क्षेत्रीयसहयोगस्य प्रवर्धनमस्ति। शिखर सम्मेलनस्य आयोजनं विदेशमन्त्रालय भारतीयोद्योगपरिसङ्घयोः सहयोगेन ऑगस्ट मासस्य 6 दिनाङ्कतः 8 दिनाङ्कं यावत् भवेत्।
सर्वोच्चन्यायालयेन निर्णीतं यत् दिल्ल्याः उपराज्यपालः दिल्ली नगर निगम इत्यत्र एल्डरमैन इति पदाय नियुक्तिं कर्तुं शक्नोति। अतः केजरीवाल प्रशासनस्य परामर्शस्य तत्र आवश्यकता नास्ति। उपराज्यपालस्य एतस्य निर्णयस्य विरुद्धं दिल्ल्याः केजरीवाल प्रशासनं सर्वोच्चन्यायालयं गतवत् आसीत्। सर्वोच्चन्यायालये एतस्मिन् प्रकरणे वादश्रवणं विहितं। निर्दिष्टं च यत् उपराज्यपालः प्रशासनस्य परामर्शेण विना दिल्ली नगर निगम इत्यत्र एल्डरमैन इत्यस्य नियुक्तिं कर्तुं शक्नोति। उपराज्यपालस्य एषः अधिकारः अस्ति। अयोध्यायां जाते सामूहिक दुष्कर्म प्रकरणे समाजवादीदलं सततं संकटं सम्मुखीकरोति। भाजपादलीयस्य राज्यसभा सदस्य बाबूराम निषाद इत्यस्य नेतृत्वे अयोध्यां गतेन त्रिसदस्यात्मिकया समित्या स्वीयं तथ्यान्वीक्षणपरं प्रतिवेदनं शीर्षसंघटनाय समर्पितं। प्रतिवेदनमेतत् चतुःपृष्ठात्मकम् अस्ति। एतस्मिन् च प्रतिवेदने समित्या प्रमुखविषयाः लिखिताः। विशेषरूपेण सपादलम् आलक्ष्य साक्षात् प्रहारः कृतः। स्थानीयरक्षिणां भूमिकया सह अनुदानराशिवर्धनपरः विषयः अपि एतस्मिन् एव प्रतिवेदने उल्लिखितः अस्ति। संस्कृताध्ययनाध्यापनक्रमः औपचारिकरूपेण विश्वविद्यालयादिषु जायते एव, परं दूरस्थशिक्षाप्रकल्पेन अपि संस्कृतस्य अध्ययनम् अध्यापनं च निर्बाधं जायेत। एतदर्थं केन्द्रीयसंस्कृतविश्वविद्यालयस्य मुक्तस्वाध्यायपीठं बहुभ्यः वर्षेभ्यः संलग्नमस्ति। अत्र देशस्थाः विदेशस्थाः जनाः अपि समयसीमाम् अविगणय्य संस्कृतं पठितुं शक्नुवन्ति। अत्र अनेके पाठ्यक्रमाः एतस्मिन् सत्रे योजिताः सन्ति। एतदेव आलक्ष्य मुक्तस्वाध्यायपीठस्य निदेशकं प्रोफेसर रत्नमोहन झावर्यं सम्मिल्य संवादः साधितः अस्मदीयसहयोगिना डॉक्टर नारायण दत्त मिश्रेण। अद्य अस्मत्समक्षं राजते केन्द्रीयसंस्कृतविश्वविद्यालयस्य मुक्तस्वाध्यायपीठस्य निदेशकः प्रोफेसर रत्नमोहन झावर्यः। महोदय, मुक्तस्वाध्यायपीठे एतस्मिन् सत्रे के विशिष्टाः पाठ्यक्रमाः योजिताः सन्ति? मुक्तस्वाध्यायपीठेन अनेके पाठ्यक्रमाः प्रारब्धाः वर्तन्ते। तत्र कक्षाधारितपाठ्यक्रमाः वर्तन्ते, शास्त्राधारितपाठ्यक्रमाः वर्तन्ते, एवमेव ग्रन्थाधारितपाठ्यक्रमाः अपि वर्तन्ते। केचन छात्राः पठितुं कक्षाधारेण आगच्छन्ति, केचन तु सम्पूर्णशास्त्रस्य अध्ययनं कर्तुम् इच्छन्ति। तेषामपि प्रमाणपत्रीयपाठ्यक्रमात् आरभ्य सर्टिफिकेट् कोर्स्तः आरभ्य विशारदपर्यन्तं पाठ्यक्रमाः वर्तन्ते। एवं च केचन तादृशाः अपि भवन्ति ये केवलम् एकस्य ग्रन्थविशेषस्य अध्ययनं कर्तुं वाञ्छन्ति। यथा कश्चन महाभाष्यस्य वाञ्छति, कश्चन मुहूर्तचिन्तामणेः वाञ्छति, कश्चन अभिज्ञानशाकुन्तलस्य वाञ्छति। तर्हि तादृशानां कृते अपि ग्रन्थविशेषाधारेण वयम् अध्यापनं कुर्मः। मुक्तस्वाध्यायपीठस्य किं नाम विशिष्टं तथ्यं यद्वारा संस्कृताः नाम संस्कृतछात्राः अथवा संस्कृतप्रेमिणः येपि भवेयुः ते संस्कृतम् अधिगन्तुं सिद्धाः भवेयुः? सत्यं, बहु सम्यक् प्रश्नः पृष्टः भवता। अन्यविश्वविद्यालयानाम् एवं च मुक्तस्वाध्यायपीठस्य अयमेव कश्चन भेदः, इदमेव वैशिष्ट्यं यत् अन्यत्र तु विश्वविद्यालयस्य सौकर्यानुसारेण अध्येतृभिः पठनीयं भवति, परन्तु मुक्तस्वाध्यायपीठम् अध्येतॄणां सौकर्यानुसारेण समयस्य निर्धारणं करोति, एवं च समयसारणीं निर्माति। यथा वैदेशिकाः छात्राः अपि भवन्ति, अस्मद्देशीयाः छात्राः अपि भवन्ति, येषां छात्राणां यदा सौकर्यम् अस्ति ते आदावेव टाइम स्लॉट इति उच्यते, ते समयविशेषं चिन्वन्ति। तदाधारेण प्रातः 4:30 आरभ्य रात्रौ 10 यावत् अस्माकं मुक्तस्वाध्यायपीठस्य अध्यापकाः अध्यापयन्तः भवन्ति। महोदयेन विज्ञापितं यत् मुक्तस्वाध्यायपीठे वस्तुतः अनेके पाठ्यक्रमाः सन्ति, यदर्थं ये संस्कृतप्रेमिणः सन्ति ते तत्र आगत्य स्वप्रवेशादिकं कर्तुं प्रभवन्ति। दृश्याङ्कनकारेण कुमारदत्तेन सह नारायणदत्तमिश्रः, DT न्यूज़। एतत् हि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।